अथाष्टादशः सर्गः। सददर्शासने रामो विषण्णम् पितरम् शुभे कैकेय्या सहितम् दीनम् मुखेन परिशुष्यत स पितुश्चरणौ पूर्वमभिवाद्य विनीतवत् ततो ववन्दे चरणौ कैकेय्याः सुसमाहितः रामेत्युक्त्वा तु वचनम् बाष्पपर्याकुले क्षणः शशाक नृपतिर्दीनो नेक्षितुम् नाभिभाषितुम् तदपूर्वम् नरपतेर्दृष्ट्वा रूपम् भयावहम् रामोऽपि भयमापन्नः पदास्पृष्ट्वेव पन्नगम् इन्द्रियैरप्रहृष्टैस्तम् शोकसन्तापकर्षितम् निःश्वसन्तम् महाराजम् व्यथिताकुलचेतसम् ऊर्मिमालिनमक्षोभ्यम् क्षुभ्यम् तमिव सागरम् उपप्लुतमिवादित्यमुक्तानृतमृषिम् यथा अचिन्त्यकल्पम् नृपतेस्तम् शोकमुपधारयन् बभूव संरब्धतरः समुद्र इव पर्वणि चिन्तयामास चतुरो रामः पितृहिते रतः किम् स्विदद्यैव नृपतिर्न माम् प्रत्यभिनन्दति अन्यदा माम् पिता दृष्ट्वा कुपितोऽपि प्रसीदति तस्य मामद्य सम्प्रेक्ष्य किमायासः प्रवर्तते सदीन इव शोकार्तो विषण्णवदनद्युतिः कैकेयीमभिवाद्यैव रामो वचनमब्रवीत् कच्चिन्मया नापराद्धमज्ञानाद्येन मे पिता कुपितस्तन्ममाचक्ष्वत्वमेवैनम् प्रसादय अप्रसन्नमनाः किम् नु सदा माम् प्रतिवत्सलः विषण्णवदनो दीनो न हि माम् प्रतिभाषते शारीरो मानसो वापि कच्चिदेनम् न बाधते सन्तापो वाभितापो वा दुर्लभम् हि सदा सुखम् कच्चिन्न किञ्चिद्भरते कुमारे प्रियदर्शने शत्रुघ्ने वा महासत्त्वे मातॄणाम् वा ममाशुभम् अतोषयन्महाराजमकुर्वन् वा पितुर्वचः मुहूर्तमपि नेच्छेयम् जीवितुम् कुपिते नृपे यतो मूलम् नरः पश्येत् प्रादुर्भावमिहात्मनः कथम् तस्मिन्न वर्तेत प्रत्यक्षे सति दैवते कच्चित्ते परुषम् किञ्चिदभिमानात् पिता मम उक्तो भवत्या रोषेण येनास्य लुलितम् मनः एतदाचक्ष्व मे देवि तत्त्वेन परिपृच्छतः किन्निमित्तमपूर्वोऽयम् विकारो मनुजाधिपे एवमुक्ता तु कैकेयी राघवेण महात्मना उवाचेदम् सुनिर्लज्जा धृष्टमात्महितम् वचः न राजा कुपितो रामव्यसनम् नास्य किञ्चन किञ्चिन्मनोगतम् त्वस्य त्वद्भयान्नानुभाषते प्रियम् त्वामप्रियम् वक्तुम् वाणी नास्य प्रवर्तते तदवश्यम् त्वया कार्यम् यदनेनाश्रुतम् मम एष मह्यम् वरम् दत्त्वा पुरा मामभिपूज्य च स पश्चात्तप्यते राजा यथान्यः प्राकृतस्तथा अतिसृज्य ददानीति वरम् मम विशाम्पतिः स निरर्थम् गतजले सेतुम् बन्धितुमिच्छति धर्ममूलमिदम् राम विदितम् च सतामपि तत्सत्यम् न त्यजेद्राजा कुपितस्तत्कृते यथा यदि तद्वक्ष्यते राजा शुभम् वा यदि वा शुभम् करिष्यसि ततः सर्वमाख्यास्यामि पुनस्त्वहम् यदि त्वभिहितम् राज्ञा त्वयि तन्न विपत्स्यते ततोऽहमभिधास्यामि न ह्येष त्वयि वक्ष्यति एतत्तु वचनम् श्रुत्वा कैकेय्या समुदाहृतम् उवाच व्यथितो रामस्ताम् देवीम् नृपसन्निधौ अहो धिङ्नार्हसे देवि वक्तुम् मामीदृशम् वचः अहम् हि वचनाद्राज्ञः पतेयमपि पावके भक्षयेयम् विषम् तीक्ष्णम् पतेयमपि चार्णवे नियुक्तो गुरुणा पित्रा नृपेण च हितेन च तद्ब्रूहि वचनम् देवि राज्ञो यदभिकाङ्क्षितम् करिष्ये प्रतिजाने च रामोऽद्व्यर्नाभिभाषते तमार्जवसमायुक्तमनार्या सत्यवादिनम् उवाच रामम् कैकेयी वचनम् भृशदारुणम् पुरा देवासुरे युद्धे पित्रा ते मम राघव रक्षितेन वरौ दत्तौ सशल्येन महारणे तत्र मे याचितो राजा भरतस्याभिषेचनम् गमनम् दण्डकारण्ये तव चाद्यैव राघव
यदि सत्यप्रतिज्ञम् त्वम् पितरम् कर्तुमिच्छसि आत्मानम् च नरश्रेष्ठ मम वाक्यमिदम् शृणु सन्निदेशे पितुस्तिष्ठ यथानेन प्रतिश्रुतम् त्वयारण्यम् प्रवेष्टव्यम् 9 वर्षाणि 5 च भरतश्चाभिषिच्येत यदेतदभिषेचनम् त्वदर्थे विहितम् राज्ञा तेन सर्वेण राघव 7 च वर्षाणि दण्डकारण्यमाश्रितः अभिषेकमिदम् त्यक्त्वा जटाचीरधरो भव भरतः कोसलपतेः प्रशास्तु वसुधामिमाम् नानारत्नसमाकीर्णाम् सवाजरथसङ्कुलाम् एतेन त्वाम् नरेन्द्रोऽयम् कारुण्येन समाप्लुतः शोकैः सङ्क्लिष्टवदनो न शक्नोति निरीक्षितुम् एतत् कुरु नरेन्द्रस्य वचनम् रघुनन्दन सत्येन महता राम तारयस्व नरेश्वरम् इतीव तस्याम् परुषम् वदन्त्याम् न चैव रामः प्रविवेश शोकम् प्रविव्यथे चापि महानुभावो राजा च पुत्रव्यसनाभितप्तः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 18 सर्गः।